श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं चतुःसप्ततितमः सर्गः। तयोस्तदा साधितयोरणाग्रे मुमोह सैन्यं हर्यूतपानां सुग्रीवनीलाङ्गदजाम्बवन्तो न चापि किञ्चित् प्रतिपेदिरेते। ततो विषन्नं समवेक्ष्य सर्वं विभीषणो बुद्धिमतां वरिष्ठः उवाच शाकामृगराजवीरान् आश्वासयन्नपतिमै वचोभिः मा बैष्ट नास्त्यत्र विषादकालो यदार्यपुत्रो ह्यवशो विषण्णो मा बैष्ट नास्त्यत्र विषादकालो यदार्यपुत्रौ ह्यवशौ विषण्णौ स्वयम्भुवो वाक्यमतो अतोद्वहन्तौ यत्साधिताविन्द्रजितास्त्रजालैः। तस्मै तु दत्तं परमास्त्रमेतत् स्वयम्भुवा ब्राह्म ममोघवीर्यं तन्मानयन्तौ युधिराजपुत्रौ निपातितौ कोत्र विषादकालः। ब्राह्ममस्त्रं ततो धीमान् मानयित्वा तु मारुतिः विभीषणवच श्रुत्वा हनुमानिदमब्रवीत् अस्मिन्नस्त्रहते सैन्ये वानराणां नरस्विनां यो यो धारयते प्राणांस्तं तमाश्वासयामहे। तावुभौ युगपत् वीरौ हनुमत् राक्षसोत्तमौ उल्काहस्तौ तदा रात्रौ रणशीर्षे विचेरतुः भिन्नलाङ्गूलहस्तोरु पादाङ्गुलि शिरोदरैः स्रवद्भिः क्षतजं गात्रैः प्रस्रवद्भिः समन्ततः पतितैः पर्वताकारैः वानरैरभि संवृतां शस्त्रैश्च पतितैर्दीप्तैर् ददृशातेव सुन्दरां सुग्रीवमङ्गदं नीलं शरभं गन्धमादनं जाम्बवन्तं सुषेणं च वेगदर्शिनमेव च मैन्दं नलं ज्योतिमुखं द्विविधं चापि वानरं विभीषणो हनुमांश ददृशातो हतान् रणे। सप्तषष्टिर्हता कोट्यो वानराणां नरस्विनाम् अह्व पञ्चमशेषेण वल्लभेन स्वयम्भुवः सागरैर्गणिभं भीमं दृष्ट्वा बाणार्दितं बलं मार्गते जाम्बवन्तं च हनुमान् स विभीषणः। स्वभावजरया युक्तं वृद्धं शरशतैश्चितं प्रजापतिगुहं वीरं शाम्यन्तमिव पावकं दृष्ट्वा समभिसङ्क्रम्य पौलस्त्यो वाक्यमब्रवीत् कश्चिदार्यशरैस्तीक्ष्णैर् न प्राणाद्वस्तितास्ततः तव विभीषण वच श्रुत्वा जाम्बवन् वृक्ष पुङ्गवः कृच्छ्रादं युधिगरन् वाक्यम् इदं वचनमब्रवीत् नैऋतेन्द्र महावीर्य स्वरेण त्वभिलक्षये विद्धगात्र शितैर्वबाणैर् न त्वां पश्यामि चक्षुषा
अञ्जना सुप्रजायेन मातरिश्वाच सुव्रत हनुमान वानर श्रेष्ठः प्राणान् धारयते क्वचित् श्रुत्वा जाम्बवतो वाक्यम् उवाचेदं विभीषणः आर्यपुत्रावतिक्रम्य कस्मात् पृच्छसि मारुतिं नैवर राजनि सुग्रीवे नांगदे नापि राघवे आर्यसंदर्शित स्नेहो यथा वायुसुते पर विभीषण वच श्रुत्वा जाम्बवान् वाक्यम् अब्रवीत् शृणु नैरुत शार्दूल यस्मात् पृच्छामि मारुतिम् अस्मिन् जीवति वीरे तु हतमव्यहतं बलं हनुमत्युज्जित प्राणे जीवन्तोऽपि मृता वयम् धरते मारुतिस्तात मारुत प्रतिमो यदि वैश्वानरसमो वीर्ये जीविताशा ततो भवेत् ततो बद्धुमपा उपागम्य विनयेनाभ्यवादयत् गृह्य चाम्भवतः पादौ हनुमान् मारुतात्मजः श्रुत्वा हनुमतो वाक्यं तदा दिव्य तथा विव्यतितेन्द्रियः पुनर्जातमिवात्मानं मन्यते प्लव गौतमः ततो ब्रवीन् महातेज हनुमन्तं च जाम्बवान् आगच्छ हरिशार्दूल वानरान् त्रातुमर्हसि नान्यो विक्रम पर्याप्त स्वमेषां परमस्सखा त्वत्पराक्रमकालोऽयं नान्यं पश्यामि कञ्चन वृक्षवानरवीराणाम् अनेकानि प्रहर्षय विशल्यौ कुरु चाप्येतौ साधितौ रामलक्ष्मणौ गत्वा परममद्वानम् उपर्युपरि सागरं हिमवन्तं नगश्रेष्ठं हनुमन् गन्तुमर्हसि ततः काञ्चनमत्युग्र वृषभं पर्वतोत्तमं कैलासशिखरं चात्र द्रक्ष्यस्यरिनिषूदन तयो शिखरयोर्मध्ये प्रदीप्तमतुलप्रभं सर्वौषधियुतं वीर द्रक्षस्योषधि पर्वतम् तस्य वानरशार्दूल चतस्रो मूर्ध्नि संभव द्रक्ष्यस्योषधयो दीप्ता दीपयन्तीर्दिशो दश मृत संजीवनीं चैव विशल्यकरणीमपि सुवर्णकरणीं चैव सन्धानीं च महौषधीं ता सर्वा हनुमन् गुह्य क्षिप्रमागन्तुमर्हसि आश्वासय हरीन् प्राणै योज्य गन्धमहात्मज श्रुत्वा जाम्बवतो वाक्यं हनुमान् मारुतात्मजः आपूर्यत वायुवेगैरिवार्णवः स पर्वत तटाग्रस्तः पीडयन्यर्वतोत्तमं हनुमान् दृश्यते वीरो द्वितीय इव पर्वत हरिपाद विनिर्भग्नो निशसाद स पर्वतः न शशाक तथात्मानं वोढुं वृषनिपीडितः तस्य पेतुर्नगा भूमौ हरिवेगाश्च जज्वलुः शृङ्गानि च व्यकीर्यन्ति पीडितस्य हनुमता तस्मिन् सम्पीड्यमाने तु भग्नद्रुमाशिलातले नशेकुर्वानरास्तातुं गूर्णमाने न गौतमे सागूर्णितमहाद्वारा प्रभग्नगृह गोपुरा लङ्का त्रासाकुला रात्रौ प्रनृत्येवाभवत्तदा पृथिवीधर सङ्काशो निपीड्य पृथिवीधरन् पृथिवीं क्षोपयामास सार्णवां मारुतात्मजः आरुरोह तदा तस्मात्
धर्मलयपर्वतं मेरुमन्दरसङ्काशं नानाप्रस्रववनाकुलं नानाद्रुमलताकीर्णं विकासिकमलोत्पलं सेवितं देवगन्धर्वैः षष्टियोजनमुच्छ्रितं विद्याधरैर्मुनिगणैरप्सरोभिर्निषेवितम् निषेवितं नानामृगगणाकीर्णं बहुकन्दरशोभितं सर्वनाकुलयस्तत्र यक्षगन्धर्वकिन्नरान् हनुमान् मेघसङ्काशो ववृधे मारुतात्मजः पद्भ्यां तु शैलमावृत्य वड्वासुकवन्मुखम् विवृत्योगं विवृत्योग्रं ननादोच्चैः त्रासयन् रजनीचरान् तस्य नानाद्यमानस्य श्रुत्वा निनदमुत्तमं लङ्कास्था राक्षसन् राक्षसव्याघ्र न शोकस्पन्दितुं क्वचित् नमस्कृत्वा समुद्राय मारुतिर्भीमविक्रम राघवार्थे परं कर्म समीहत परन्तपः सपृच्छमुद्यम्य भुजङ्गकल्पं विनम्य पृष्टं श्रवणे निकुम्ब्य विकृत्य वक्त्रं वटवासुका भयाप्लुवे वयापुप्लवे व्योम्नि सचण्ड वेगः सवृक्षखण्डांस्तरसा जगार शैलान् शिलान् प्राकृतवानरांश बाहूरुवेगोद्गतसम्प्रणुन्नास्ते क्षीणवेगा सलिले निपेतुः सतौ प्रसार्योर् गभोगकल्पौ भुजौ भुजङ्गारिनिकाशवीर्यः जगाम शैलं नगराजमग्नं मग्भ्यं दिश प्रकर्षन्निव वायुसूनुः ससागरं गूर्णितबीचिमालं तदम्बसा भ्रामित सर्वसत्त्वं समीक्षमानः सहसा जगाम चक्रं यथा विष्णुकराग्रमुक्तम् पर्वतान् पक्षिगणान् सरांसि नदीस्तटाकानि पुरोतमानि सपीताञ्जनांस्तानपि सम्प्रतिवीक्ष्य जगाम वेगत् पितृ तुल्यवेगः आदित्यपतमाश्रित्य जगाम सह गतश्रमः हनुमान् स्वरितो वीरः पितुस्तुल्यपराक्रमः जवेन महता युक्तो मारुतिर्वात रंहसा जगाम हरिशार्दूलो दिश शब्देन नादयन् स्मरज्जाम्बवतो वाक्यं मारुतिर्भीमविक्रमः ददर्श सहसा चापि हिमवन्तं महाकपिः नानाप्रस्रवनोपेतं बहुकन्दरनिर्जरं श्वेताब्रवचसङ्काशैः शिखरैश्चारुदर्शनैः शोभितं विविधैः वृक्षैः अगमत् पर्वतोत्तमम् सतं समासाद्य महानगेन्द्रम् अतिप्रवृद्धोत महे मद्शृङ्गम् ददर्श पुण्यानि महाश्रमाणि सुरार्षि सङ्गोत्तमम सेवितानि स ब्रह्मकोशं रजतालयं च शक्रालयं रुद्रशरप्रमेक्षं हयाननं ब्रह्मशिरश्च दीतं ददर्श वैवस्वत किङ्करांश वह्यालयं वैश्रवणालयं च सूर्यप्रभं सूर्यनिबन्धनं च ब्रह्मालयं शङ्करकार्मुकं च ददर्शनाभिं च वसुन्धरायाः कैलासमुग्रं हिमवच्छिलां च तं वै वृषं काञ्चनशैलमग्र्यम्
प्रदीप्त सर्वोषध सर्वोषधि संप्रदीप्तं ददर्श सर्वोषधि सर्वोषधि पर्वतेन्द्रं सतं समीक्षान लराशिदीप्तं विशिष्मये वासव दूतम सूनुः आप्लुत्यतम चौषधि पर्वतेन्द्रं ततोषधीनां विचयं चकार सज्ञोजन सहस्राणि समदीप्त महाकपिः दिव्यौषधिधरं शैलं व्यचरन् मारुतात्मजः महैषध्यस्ततः सर्वास्तस्मिन् पर्वतसत्तमे विज्ञायार्तिनमायान्तं ततो जग्मुरदर्शनं सता महात्मानुमान पश्यन् चुकोश रोषाञ्च भृशं ननाद अमृष्यमानोऽग्निसमान चक्षुर् मही गदरेन्द्रं तमुवाच वाक्यं किमेतदेवं सुविनिश्चितं ते यद्राघवेनासि कृतानुकंपय कंपः पश्याद्य मद्बाहुबलाभिभूतो विकीर्णमात्मानस्मतो नरेन्द्र नगेन्द्र तस्य शृङ्गं सनगं सनागं सकाञ्चनं दातु सहस्रजुष्टं विकीर्णकूटं ज्वलिताग्रकसातुं प्रगृह्य वेगात् सहसोन्ममात सतं समृत्पाट्य समुत्पपात वित्राम्य लोकान् ससुरान् सुरेन्द्रान् सन्तूयमान स्वचरैरनेकैर् जगाम वेगात् गरुडोग्रवै वेगः सभास्कराद्वानमनुप्रपन्नस्तं प्रपन्नस्तं भास्करावं शिखरं प्रगृह्य बभौ तदा भास्कर सन्निकाशो स्वे समीपे प्रतिक भास्कराभः सतेन शैलेन भृशम्भराज शैलोपमो गन्धवहात्मजस्तु सहस्रधारेण सपावकेन चक्रेण स्वे विष्णुरिवार्पितेन तं वानराप्रेक्ष्य तदा वे विनेदुः सतानपि प्रेक्ष्य मुदाननाद तेषां समुत्कृष्टरवं निशम्य लङ्कालया भीमतरं विनेदुः तथा महात्मानि पपात तस्मिन् शैलोत्तमे वानरसैन्यमध्ये हर्युत्तमेभ्य शिरसाभिवाद्य विभीषणं तत्र च सहजे सह नावत्युभौ मानुषराजपुत्रौ तं गन्धमाग्राय महौषधीनां बभूवतुस्तत्र तदा विशाल्या उत्तस्तुरन्ये च हरी प्रवीरा सर्वे विशल्या विरुजाक्षणेन हरिप्रवीरान् शहतांशये स्युः गन्धेन तासां प्रवरोषधानां सुप्तानि शन्तेष्विव संप्रबुद्धाः यथा प्रभृतिलङ्कायां युध्यन्ते हरिराक्षसाः तदा प्रभृति मानार्थमाज्ञया रावणस्य च ये हन्यन्ते रणे तत्र राक्षसा कपिकुञ्जरैः हतास्तु क्षिप्यन्ते सर्वे एव तु सागरे ततो हरिगन्धवहान् वहात्मजस्तु तमोषधिशैलमुदग्वेगः निनाय वेगादिमवन्तमेव पुनश्च रामेण समाजगाम इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे चतुःसप्ततिसमः सर्गः।